Start. श्री मातृ नमः हर्यो श्री गणेश शारदा गुरुभ्यो नमः अगजाननं पद्ममार्गं गजाननं महर्निषं अनेगतं तं भक्तानां एकदंतं उबास्महे श्री महागणपतये नमः गुरुवे सर्वलोकानां विषजे बवरोकिनां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः अस्मत् श्रीगुरुशरणारविन्दाभ्यं नमः पीताम्बरं करविराजितसङ्गचक्रं गौमोदकस्ससिजं करुणा समुद्रं राधासहायम् अतिसुन्दरमन्दहासं वादालयेशम् अनिशं हृदि भावयामि सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द दशकम् एवन् केशीवदवयो मासुरवदश यत्नेषु सर्वेष्वपि नाविसबोजि सारि हरि ओम् यत्नेषु सर्वेष्वपिनावकेशिकेशिसबोजिसितुबन्धुः त्वां सिन्धुजावाप्य इदीव मत्वा सम्प्राप्तवान् सिन्धुजवाचि रूपः गन्धर्वदामेष गदोऽभिरुषैः नादैः समुत्तेजित सर्वलोगः भवद्विलोगावधि गो बाबाह पुनर पुनरापदत्वां पुनरा दाक्ष्यार्पिदाङ्गरेस्तव दाक्षयेश शिक्षे बवक्षो भुवि नाम पादं निशम्य स्वनोऽभिसख्यं तदि देवमोहात् प्रवञ्चयन्नस्य गुराञ्जलं त्राक्मुं सचिषे दूरदूरं सम्मूर्छितो बीह्यदिमूर्छितेन क्रोधोष्मनाकादिदूर् त्वं वाहदण्डे कृदधीश्च वाह दण्डं न्यदादस्य मुखे तदानीं तत् वृत्तिरुत्त स्वस्य गदासुः सप्तिभवन्नप्ययमैक्यमागात् आलम्बमात्रेण बसोऽसुराणां प्रसादके नूत्नयिवा स्वमेते कृदेत्वया त्वया हर्षवसात् सुरेन्द्राः वां तुष्टुः केशव नाम देयं कंसाय दे सौरिसुदत्त्वमुक्त्वा तं तत्त्वदोत्कं प्रदिरुत्यवाचा प्राप्तेन शबणावसाने श्रीनारदेन त्वमिपष्टुदो गुः कदापि गो बस्सह काननान्दे निलायना क्रीडनलोलुभं त्वां मयात्मजाप्राभदुरन्दमायवो व्यामोभिदो व्यामे व्यामसरोपरोदी सोरबालायिधवल्लवेषु पशुसुंसः गुहा सुकृत्वापि ददे शिलाभिः त्वया सबुदत्वा दत्वा परिमर्तितोऽभूत् एवं विदैश्चात्पुदकेलिपदैः आनन्दमूर्छा मधुलाम्रजस्य पदे पदे नोदनयन्नसीमां परात्मरूभिन् भवनेशभायाः सर्वत्र गोविन्दनामसंकीर्तनं गोविन्द गोविन्द हरि நான் நியூட்ல படிக்கிறீங்க கேட்கல இப்ப கேக்குதா மேம் ஆ केशिवदमु दशगम् एवति ओन् केशिवदमुं व्योमवदमुं यत्नेषु सर्वेष्वपि नावकेशी केशी, केशी सभोजेसि दुरिष्टबन्धुः तं सिन्धुजावाप्य इदीव मत्वा सम्प्राप्तवान् कन्दर्वतामेश कदो विरुक्षैः नादैः समुत्तेजित सर्वलोकः भवद्विलोकावतिकोपवाटिं प्रमर्त्य पापः पुनरापद त्वां दाक्ष्यार्पितां क्रेस्तव दाक्ष्य एषः शिक्षो बवक्षो भुवि नाम पादं भृगुः पदा कादकदां निशम्य स्वेनापि सख्यं तदिदीव मोहात् प्रवञ्चयुन्नस्य कुराञ्जलं त्राग् अमुं च चिक्षेपि तदूरदूरं सम्मुर्चितोऽपि द्युतिमूर्छितेन क्रोधोष्मनाखादिदुमातुदस्त्वां त्वं वाह तण्डे कृतदिश्च तण्डं यदा तस्य मुखे तदानीं ृत्तिरुत्थस्वसनो कदासुः सब्धिभवन्नव्य अमैकमागात् आलम्पमात्रेण पशो इवा स्वमेध कृते त्वया हर्षवशात् सुरेन्द्रः त्वां तुष्टुबु केशवनामधेयं कं शायते सौरिसुतत्वमुक्त्वा तं तत्त्वदोक्तम् प्रतिरुत्य वाचा प्राप्तेन केशी क्षपनावसाने श्रीनारदेन त्वमपिष्टु कदापि गोपैः सहकाननां ते निलायनक्रीडनललोलुपं त्वां मयात्मजं प्रापथुरन्तमायो व्योमापितो व्योमचरो बरोति स चोरपालायिधवल्लवेषु चोरायितो चोपशुषु पशुं गुहासु कृत्वा पितते गुहासु कृत्वा पितते शिलाभिः त्वया च भूत्वा परिमर्तितोऽभूत् एवं विदैश्चाद्बुदकेलिभेदैः आनन्दमूर्च्छाम् अतुलां व्रजस्य पते पतेऽनूदनयन्नसीमां परात्मरूपिन् पवने शपायाः नारायणाखिल गुरो भगवन् नमस्ते